धान्यः असौ यः साम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुंहेडीमहे असव्यो वसरपतिनीलग्रीवो विलोहितः उतैनं गोपा अदृषण्णदृषण्णुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानोऽहं तेभ्योऽकरन्नमः प्रमुञ्जधन्वनस्वमुभयोरार्त्नियोर्जां याश्च ते हस्तैषवपराता भगवोपपा अवतत्यधनुः स्वगुंसहस्राक्षसतेषु धे निशीर्यशल्यानां मुखा शिवो नः सुमना भव धनुः कवर्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्ते शव आभुरस्य निषङ्गतिः याते हे हेतिष्टमहस्ते बभूव ते धनु तयास््मा विश्वतस्व मा नमस्ते अस्वायु ना तयधृष्णवे उभ्या नमो बाहुभ्यां तव धनने